रामायण सुंदरकांड चतुर्विंशः सर्गः। ततः सीतां समस्तास्थ राक्षस्यो विकृताननाः परुषं परुषा नार्या ऊचुस्तां वाक्यमप्रियं किं त्वमन्तःपुरे सीते सर्वभूतमनोहरे महार्हाशयनोपेते न वासमनुमन्यसे मानिषी मानुषस्यैव भार्या त्वं बहुमन्यसे प्रत्याहारमनोरामन्न त्वं जातो भविष्यसि त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसङ्गम्य विहरस्व यथा सुखं मानुषी मानुषं तं तो राममिच्छसि शोभने राज्यद्भ्रष्टमसिद्धार्थं विक्लवं त्वमनिन्दिते राक्षसीनां वचः श्रुत्वा सीता पद्मनिभेक्षणा नेत्राभ्यामश्रुपूर्णाभ्यामिदं वचनमब्रवीत् यदिदं लोकविद्विष्टं मुदहारथसङ्गताः नैतन्मनसि वाक्यं मे किल्बिषं प्रतिभाति वः न मानुषी राक्षसस्या भार्या भवितुमर्हति कामं खादतमां सर्वा न करिष्यामि वो वचः दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः तं नित्यमनुरक्तास्मि यथा सूर्यं सुवर्चला यथा शची महाभागा शक्रं समुपतिष्ठति अरुन्धती वसिष्ठं च रोहिणी शशिनं यथा लोपामुद्रा यथागस्त्यं सुकन्या च्यवनं यथा सावित्री सत्यवन्तं च कपिलं श्रीमती यथा सौदासं मदयन्ती वा केशिनी सगरं यथा नैषदं दमयन्ती वा भैमीपतिमनव्रता तथाहमिक्त्वा कुवं वरं रामं पतिमनुव्रता सीताया वचनं श्रुत्वा राक्षस्यः क्रोधमूर्छिताः भत्सयन्ति स्म परुषैर्वाक्यैरावणचोदिताः अवलीनः स निर्वाक्यो हनुमान् शिंशुपाद्रुमे सीतां सन्तर्जयन्ते स्था राक्षसीरशृणोत् कपिः तामभिक्रम्य संक्रुद्धा वेपमानां समन्ततः भृशं संललिहृद्दीप्तां प्रलम्बान् दशनच्छदान् ऊचुश्चापरमक्रुद्धाः प्रगृह्याशु परश्वधान् नेयमर्हति भर्तारं रावणं राक्षसाधिपं सम्भत्स्यमाना भीमाभिराक्षसीभिर्वरानना सा बाष्पमपमार्जन्ती शिंशुपां तामुपागमत् ततस्तां शिंशपां सीता राक्षसेभिः समावृता अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुता तां कृशां दीनवदनां मलिनाम्बरधारिणीं भर्त्सयाञ्चक्रिरे सीतां राक्षस्यास्तं समन्ततः ततस्तां विनता नामा राक्षसी भीमदर्शना अब्रवीत् कुपिताकारा कराला निर्णतोदरी सीते पर्याप्तमेतावद्भर्तुस्नेहो निदर्शितः सर्वत्रातिकृतं भद्रे व्यसनायोपलक्ष्यल्पते परितुष्टास्मि भद्रं ते मानुषस्ते कृतो विधि मामपि तो वचः पृथ्यं ब्रुवन्त्याः कुरु मैथिली रावणं भज भर्तारं सर्वरक्षसां विक्रान्तं रूपवन्तं च सुरेशमिव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियदर्शनं मानुषं कृपणं रामा त्यक्त्वा रावणमाश्रया दिव्याङ्गरागा वैदेही दिव्याभरणभूषिता अद्य प्रभृति सर्वेषां लोकनामीश्वरी भव अग्ने स्वाहा यथा देवी शचीवेन्द्रस्य शोभने किं ते रामेण वैदेही कृपणेनागतायुषा
एतदुक्तं च मे वाक्यं यदि त्वं न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम् अन्यातो विकटा नामालम्बमानपयोधर अब्रवीत् कुपितासीतं मुष्टिमुद्यम्य गर्जति बहून्यप्रियरूपाणि वचनानि सुदुर्मते अनुक्रोशान्मृदत्वाच्छाषोढानि तव मैथिली न च नः कुरुषे वाक्यं हितं कालपुरःसरम् आनीतासि समुद्रस्यापारमन्यैर्दुरासदं रावणान्तःपुरं घोरं प्रविष्टा चासि मैथिली रावणस्य गृहे रुद्धामस्माभिस्तु सुरक्षितां न त्वां शक्तः परित्रातोमपि साक्षात् पुरन्दरः कुरुष्वाहितवादिन्या वचनं मम मैथिली प्रपातेना त्यजाशोकमनर्थकं भज प्रीतिं प्रहर्षञ्चाते त्यजैतां नित्यदैन्यतान् सीते राक्षसराजेन सह क्रीडा यथा सुखं जानाहि यथा भीरु स्त्रीणां यौवनमध्रुवं यावन्नाते व्यतिक्रामे तावत् सुखमवाप्नुहि उद्यानानि च रम्याणि पर्वतोपवनानि च सह राक्षसराजेन चरं त्वं मदिरेक्षणे श्रीसहस्राणि सप्तवशे स्थास्यन्ति सुन्दरी रावणं भर्तारं सर्वरक्षसाम् उत्पाट्यवाते हृदयं भक्षयिष्यामि मैथिली यदि मे व्याहृतं वाक्यं न यथावत् करिष्यसि ततश्चण्डोदरी नामा राक्षसी क्रोधमूर्छिता भ्रामयन्ती महच्चूलम् इदं वचनमब्रवीत् इमां हरिणलोलाक्षीं त्रासोत्कम्पिपयोधरां रावणेनाहृतां दृष्ट्वा दौहृदो मे महानभूत् यत्कृत्प्लीहात् मथोत्पीडं हृदयं च सबन्धनम् आन्त्राण्यपि तथा शीर्षं खादेयामिति मे मतिः ततस्तु प्रघसा नामा राक्षसी वाक्यमब्रवीत् कण्ठमस्या नृशंसायाः पीडयामा किमास्यते निवेद्यतां ततो राज्ञे मानुषी सा मृतेतिह नात्रा कश्चन सन्देहः खादतेति स वक्ष्यति ततस्त्वजामुखी नामा राक्षसी वाक्यमब्रवीत् विशस्येमां ततः सर्वाः समान् कुरुत पिण्डकान् विभजामा ततः सर्वाः विवादो मे न रोचते पेयमानीयतां क्षिप्रं लेह्यमुच्छावचम्बहु ततः शूर्पणखा नामा राक्षसी वाक्यमब्रवीत् अजामुख्या यदुक्तं हि तदेव मम रोचते सुराजानीयतां क्षिप्रं सर्वशोकविनाशिनी मानुषं मां समास्वाद्या नृत्यामोथा निकुम्भिलाम् एवं सम्भर्स्यमाना सा सीतासुरसुतोपमा राक्षसेभिः सुघोराभिर्धैर्यमुत्सृज्य रोदति तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे राक्षसी निर्भर्त्सनं नाम चतुर्विंशः सर्गः। अथ पञ्चविंशः सर्गः। सीता निर्वेदः तथा तासां वदन्तीनां परुषं दारुणं बहु राक्षसी नाम सौम्यानां रुरोदा जनकात्मजा एवमुक्ता तु वैदेही राक्षसीभिर्मनस्विनी उवाचा परमत्रास्ता बाष्पगद्गदया गिरा न मानुषी राक्षसस्या भार्या भवितुमर्हति कामं खादतमां सर्वा न करिष्यामि वो वचः सा राक्षसी मध्यगता सीतासुरसुतोपमा न शर्मलेभे दुःखार्ता रावणेन च तर्जिता वेपते स्माधिकं सीता विंशतिवाङ्गमात्मनः
वने यूथा परिभ्रष्टा मृगी कोकैरिवार्दिता सा त्वशोकस्य विपुलां शाखामालम्ब्य पुष्पितां चिन्तयामास शोकेन भर्तारं भग्नमानसा सा स्नापयन्ती विपुलौ स्तनौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य ददान्तमधिगच्छति सा वेपमाना पतिता प्रवाते कदली यथा राक्षसीनां भयत्रस्ता विषण्णवदनाभवत् तस्या सा दीर्घविपुला वेपन्त्या सीतया तदा ददृशे कम्पिनी वेणी व्याली वा परिसर्पति सा निःश्वसन्ती दुःखार्ता शोकोपहतचेतसा आर्ताव्यसृजदश्रूणि मैथिली विललापः हा रामेति च दुःखार्ता हा पुनर्लक्ष्मणेति च हा श्वश्रो मम कौसल्ये हा सुमित्रेति भामिनी लोकप्रव्रादसत्योऽयं पण्डित्यैः समुदाहृतः अकाले दुर्लभो मृत्युः स्त्रिया वा पुरुषस्य वा यत्राहमेवं क्रूराभिराक्षसीभिरिहार्दिता जीवामि हीनरामेण मुहूर्तमपि दुःखिता एषाल्पपुण्या कृपणा विनशिष्याम्यनाथवत् समुद्रमध्ये नः पूर्णा वायुवेगैरिवाहता भर्तारं तमपश्यन्ती राक्षसी वशमागता सीदामि खलु शोकेन कोलं तोयहतं यथा तं पद्मदलपत्राक्षं सिंहविक्रान्तगामिनं धन्याः पश्यन्ति मे नाथं कृतघ्नं प्रियवादिनं सर्वथा तेन हीनाया रामेणा विदितात्मना तीक्ष्णं विषमिवास्वाद्या दुर्लभं मम जीवितम् कीदृशं तु मया पापं पुरा जन्मान्तरे कृतं यनेदं प्राप्यते दुःखं मया घोरं सुदारुणं जीवन्तं त्यक्तुमिच्छामि शोकेन महतावृता राक्षसीभिश्च रक्ष्यन्त्या रामो नासाध्यते मया धिगस्तु खलु मानुष्यं धिगस्तु परवश्यतां न शक्यं यत्परित्यक्तुम् आत्मच्छन्देन जीवितम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे सीतानिर्वेदो नाम 25 सर्गः। अथ 26 सर्गः। प्राणत्यागसम्प्रधारणं प्रसक्ताश्रुमुखीतेवं ब्रुवन्ती जनकात्मजा अधोमुखमुखी बाला विपुलप्तुमुपचक्रमे उन्मत्ते वा प्रमत्ते वा भ्रान्तचित्ते वा शोचति उपावृत्ता किशोरी वा विवेष्टन्ती महीतले राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमथ्याः मानीता क्रोशति बलात् राक्षसी वशमापन्ना भत्स्यमाना सुदारुणं चिन्तयन्ती सुदुःखार्ता नाहं जीवितुमत्सहे न हि मे जीवितेनार्थो नैवार्थेर्न च भूषणैः वसन्त्या राक्षसी मध्ये विना रामं महारथम् अश्मसारमिदं नूनामथमाप्याजरामरम् हृदयं मम येनेदं न दुःखेनावशीर्यते दिग्मा मनार्यामसतीं याहं तेना विना कृता मुहूर्तमपि रक्षामि जीवितं पापजीविता का च मे जीविते श्रद्धा सुखे वा तं प्रियं विना भर्तारं सागरान्ताया वसुधायाः प्रियं वदं भिद्यतां भक्ष्यतां वापि शरीरं विसृजाम्यहं न चाप्यहं चिरं दुःखं सहेयं प्रियवर्जिता चरणेनापि सव्येना सा स्पृशेयं निशाचरं रावणं किं पुनरहं कामयेयं विगर्हितं प्रत्याख्यानं न जानाति नात्मानं नात्मनः कुलं यो नृशंसस्वभावेन मां प्रार्थयितुमिच्छति
छिन्ना भिन्ना प्रभिन्ना वा दीप्तवाग्नौ प्रदीपिता रावणं नोपतिष्ठेयं किं प्रलापेन वश्चिरम् ख्यातः प्राज्ञः कृतघ्नश्च सानुक्रोशश्च राघवः स्वदृत्तो निरनुक्रोशः शङ्के मद्भाग्यसंक्षयात् राक्षसानां जनस्थाने सहस्राणि 14 एनैकेन निरस्तानि समां किं नाभिपद्यते निरुद्धा रावणेनाहमल्पवीर्येण रक्षसा समर्थः खलु मे भर्ता रावणं हन्तुमाहवे विराधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः समां किं नाभिपद्यते कामं मध्ये समुद्रस्य लङ्केयं दुष्प्रदर्शन न तो राघवबाणानां गतिरोधैः विद्यते किं नु तत्कारणं येन रामो दृढपराक्रमः रक्षसापाहृतां भार्यामिष्टां नाभ्यवपद्यते इहस्तां मां न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी दर्शनं मर्शयिष्यति हृतेति योऽधिगत्वा मां राघवाय निवेदयेत् गृध्रराजोऽपि सरणे रावणेन निपातितः कृतं कर्म महत्तेन मां तथाभ्यावपद्यत तिष्ठता रावणद्वन्द्वे वृद्धेनापि जटायुषा यदि मामिह जानीयाद्वर्तमानं स राघवः अद्य बाणैरभिक्रुद्धः कुर्याल्लोकमराक्षसम् विधमेच्छा पुरीं लङ्कां शोषयेच्छा महोदधिं रावणस्य च नीचस्य कीर्तिं नाम च नाशयेत् ततो निहतनाथानां राक्षसीनां गृहे गृहे यथाहमेवं रुदति तथा भूयेन संशयः अन्विष्य रक्षसां लङ्कां कुर्याद्रामः स लक्ष्मणः न हि ताभ्यां त्रिपुर्दृष्टो मुहूर्तमपि जीवति जिता धूमाकुलपथा गृध्रमण्डलसङ्कुला अचिरेण तु लङ्केयं श्मशाना सदृशी भवेत् अचिरेणैव कालेन प्राप्स्यमेम्य मनोरथं दुष्प्रस्थानोऽयमाभाति सर्वेषां वो विपर्ययः यादृशानिह दृश्यन्ते लङ्कायामशुभानि वै अचिरेणैव कालेन भविष्यति हतप्रभा नूनं लङ्का हते पापे रावणे राक्षसाधमे शोषं यास्यति दुर्धर्षात् प्रमदा विधवा यथा पुण्योत्सवसमुत्ता वसमुत्ता छाप नष्टभर्त्री राक्षसी भविष्यति पुरी लङ्का नष्टभर्त्री यथाङ्गना नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे श्रोष्यामि न चिरादेव दुःखार्तानामिह ध्वनिं सान्धकाराः तद्योता हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः यदि नाम सशूरो मां रामो रक्तान्तलोचनः जानीयाद्वर्तमानं हि रावणस्य निवेशने अनेना तु नृशंसेना रावणेनाधमेन मे समयो यस्तु निर्दिष्टास्तस्य कालो यमागतः स च मे विहितो मृत्युरस्मिन् दुष्टेन वर्तते अकार्यं येन जानन्ति नैऋतः पापकारिणः अधर्मात्तो महोत्पातो भविष्यति हि साम्प्रतं नैते धर्मं विजानन्ति राक्षसाः पिशिताशनाः ध्रुवं मां प्रातराशार्थे राक्षसः कल्पयिष्यति साहं कथं चरिष्यामि तं विना प्रियदर्शनं रामं रक्तान्तनयनामपश्यन्ति सुदुःखिता यदि कश्चित् प्रदाता मे विषस्याद्या भवेदिह क्षिप्रं वैवस्वतं देवं पश्येयं पतिना विना नाजानाज्जीवतिं रामः समां लक्ष्मणपूर्वजः जानन्तौ तौ न कुर्यन्तां नोर्व्यां हि मम मार्गणं नूनं ममैव शोकेन स वीरो लक्ष्मणाग्रजः देवलोकमितो यातस्त्यक्त्वा देहं महीतले धन्या देवास गन्धर्वाः सिद्धाश्च परमर्षयः
मम पश्यन्ति ये नाथं रामं राजीवलोचनं अथवा न हि तस्यार्थोर्धर्मकामस्य धीमतः मया रामस्य राजर्षे भार्यया परमात्मनः दृश्यमाने भवत्प्रीतिः सौहृदं नास्त्यपश्यतः नाशयन्ति कृतघ्नास्तो न रामो नाशयिष्यति किं नु मे न गुणाः केचित् किं वा भाग्यक्षयो मम याहं सीदामि रामेण हीना मुख्येन भामिनि श्रेयो मे जीवितान्मत्तुं विहीनाया महात्मनः रामादक्लिष्टचारित्र्याच्छूराच्छित्रौ निबर्हणात् अथवा न्यस्तशस्त्रौ तौ वने मूलफलाशिनौ भ्रातरौ हीनरश्रेष्ठौ संवृत्तौ वनगोचरौ अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना सादितौ शूरौ भ्रातरौ रामलक्ष्मणौ साहमेवं गते काले मर्तुमिच्छामि सर्वथा न च मे विहितो मृत्युरस्मिन् दुःखेऽपि वर्तति धन्याः खलु महात्मानो मुनयस्त्यकिल्बिषाः जितात्मानो महाभागा येषां नास्तः प्रिया प्रिये प्रियान्ना सम्भवेत् दुःखम् अप्रियान्नाधिकं भयं ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां साहं त्यक्ता प्रियार्हेण रामेणाविदितात्मना प्राणां स्यक्ष्यामि पापस्य रावणस्य गतावशम्। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे प्राणत्यागसम्प्रधारणं नाम षड्विंशः सर्गः।